ददृशिरे किल तत्क्षणमक्षत स्तनितजृम्भितकम्बितदिक्तटाः सुषमया भवदङ्गतुलां गताः व्रजपदोपरि वारिधरास्त्वया विपुलकरकमिश्रैः तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजिदः शृण्वन् मा बिभीदेत्यभानिः। कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्द्यात् को नु व संशयोऽस्मिन् इति स हसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनुगिरिवरस्य प्रोद्धृतस्यास्य तावत् सिखतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपान् अतस्ताद् उपनिददत्ताः हस्तपद्मेन शैलं भवति विद्रुतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुः एकहस्तेन कण्डु यदि सति पशुपालाः तोषमैषन्त सर्वे। अतिमहान् गिरिरेष तु वामहे करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलं विति त्वदवलोकिभिरागति गोपकैः। अहगदाक्ष्यममुक्ष्यवटोर्गिरिं व्यदितबाहुरसाववरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत्। अचलदि त्वयि देवपदात्पदं गलितसर्वजले च गणोत्करे अपहृते मरुतां पतिः त्वदभिषङ्गिदधीं समुभाद्रवत्। शममुपेयुषि वर्षभरे तदा पशुपदेनुकुले च विनिर्गते भुवि विभो समुपाहितभूतरः प्रमुदिरैः पशुपैः परिरेभिषे। धरणिमेव पुराधृतवान् असि क्षितिधरोद्धरणे तव कश्रमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गतात्। इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गतात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।